शमुषानो यच्छतु शमादित्यौदेतिनः शिवानश्चन्दमा भवसुरुडीका सरस्वती मादेव्यो मसन्दृशे इडादेवास्त्वजिवास्तु मद्वास्तु मन्त्रो भूयास्तु मावास्तो अस्तिस्मह्यवास्तस्य भूयाद्योऽस्मान् देष्यन्त वयं विस्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्तु मा प्रतिष्ठाय अस्तिस्मह्य प्रतिष्ठस्य भूयाद्योऽस्मान् देष्यन्त वयं विस्मः आवादवाहि भेदनं विवादवाहि यत्रवः स्वगुम्भि विश्वभेदो देवानां दूतयीयते वायुवो वातो वात आसिन्धो रामरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रवः यदतो वातते गृहेर्दशनिहितः ततो नो देहि जीवसे ततो नो देहि भेदनं ततो नो मह आवह वात आवातु भेदनं शम्भो नयो भो